खुशी। अहं पतञ्जलिगुरुकुले द्वादश्याम् अधीयाना छात्रा। अद्य भवतां सर्वेषां समक्षे स्वविषयं प्रस्तोतुम् उपस्थिता अस्मि। मम विषयः श्रीमद्भगवद्गीता आधुनिकमनःशास्त्रम्। प्राचीनभारतीयदर्शनस्य विस्तृतक्षेत्रे भगवद्गीता ज्ञानपुञ्जरूपेण निहिता वर्तते। एषा मानवविकासाय समस्यासमाधानाय च गहनान्तरदृष्टिं प्रददाति। पवित्रग्रन्थमेतत् वर्षेभ्यः दार्शनिकमार्गदर्शकरूपेण जनाः स्वीकुर्वन्ति। गीतायाः न केवलम् आध्यात्मिकक्षेत्रेषु अपि तु मनोवैज्ञानिकक्षेत्रेपि अस्याः प्रासङ्गिकता वर्तते। गीता मनोवैज्ञानिकयोः परस्परान्वयसम्बन्धः। गीतायां मनोविज्ञाने च मानवमनसः व्यवहारस्य उभयोः एव समानपरिकल्पना दृश्यते। विज्ञानस्य आशयः मनसः विज्ञानेन वर्तते। गीता अपि प्राचीनकालस्य मनोवैज्ञानिकशास्त्रमेव वर्तते। गीतायां मनसम्बन्धिनां सर्वेषां रोगाणां निराकरणं वर्णितं वर्तते। आधुनिकसमाजे जनाः शारीरिकरोगापेक्षया अधिकं मानसरोगेण ग्रसिताः वर्तन्ते चेत् गीतायाम् आधुनिकयुगे मनुष्यस्य प्रमुखा समस्या का? गीता तथा च आधुनिकसमाजः। आधुनिकयुगे मनुष्यस्य प्रमुखा समस्या का अस्ति? अस्मिन् वैज्ञानिकतकनीककालक्रमे समाजे निवसन्तानां जनानां नैतिकमूल्यानां ह्रासः जायते। समाजे गुणात्मकमूल्येभ्यः मात्रात्मकमूल्यानां सततमेव वृद्धिः दृश्यते। गुणात्मकमूल्याः सर्वथा जनैः उपेक्ष्यन्ते। जनाः बाह्यपक्षेण समृद्धिं प्राप्नुवन्ति, परं तेषाम् आन्तरिकद्वन्द्वाः तान् दरिद्रं स्थापयन्ति। जनाः अहर्निशमेव एतेभ्यः द्वन्द्वेभ्यः मुक्ताः भवितुं प्रयासरताः, परम् एते मूढाः भौतिकपदार्थव्युत्पन्नानां द्वन्द्वानाम् उपचारं भौतिकपदार्थैः एव कर्तुं संलग्नाः। आधुनिकसमाजः मानवविजयस्य युगो वर्तते। मानवः स्वमेधया सर्वप्रकारपदार्थानां नियन्त्रणम् अकरोत्, परम् अद्यावधि यावत् सः मनःविजेता न जातः। सिद्धान्तेन एतेन च स अज्ञातो तिष्ठति। यः मनश्जेतुं न समर्थः तस्य अन्यपदार्थनियन्त्रणं तु सर्वथा व्यर्थः एव। मानवः ज्ञानयुक्तो तु अभवत्, परं तज्ज्ञानं प्रज्ञायां परिवर्तयितुम् अशक्यः। तस्य मेधया तु प्रशंसनीया, परं विवेकहीना मेधा तु व्यर्था एव। रागद्वेषौ, कामक्रोधौ, लोभमोहौ, आसक्तसमाः च नैके विषयाः सन्ति, ये मानवो योग्यतां गर्ते पातयन्ति। एतैः दुर्गुणैः युक्तः मानवः न कदाचित् सन्मार्गम् अनुसरितुं शक्नोति। आधुनिकयुगे गीतायाः आवश्यकता कथं वर्तते चेत् एतेषां सर्वेषां समस्यानां निवारणं सर्वसमाधानयुक्तया गीतया एव कर्तुं शक्यते। भगवतः श्रीकृष्णस्य एतादृशी रचना सर्वेषाम् अन्तर्द्वन्द्वानां नाशं कर्तुं समर्था वर्तते। मानवः यैः आन्तरिकशत्रुभिः अशान्तो वर्तते, तथा च तस्य मनोवैज्ञानिकी अपूर्णता दृश्यते, तेषां समाधानं गीतायामस्ति। गीतायाः उद्बोधनम् आधुनिकसमस्यानां कृते एकं प्रयोगात्मकं मार्गदर्शनं प्रस्तौति। गीता मानवजीवनस्य कृते एका शक्तिदायिनी, प्राणदायिनी च रचना अस्ति, या श्रीकृष्णस्य शाश्वतसन्देशान् प्रदर्शयति। गीतायां ज्ञानयोगः, भक्तियोगः, कर्मयोगः, त्रिगुणविभागः, अनासक्तिः च सदृशान् अनेकविषयाः ये मानवहिताय उपयोगिनः सन्ति। जनाः रागद्वेषकामक्रोधसमैः दोषैः युक्ताः सन्ति। ते अबोधाः सन्ति यत् एते मनुष्याणां महारिपवः सन्ति। गीतायाम् उक्तं यत् ध्यायतो विषयान् पुंसः सङ्गस्तेषूपजायते, सङ्गात् सञ्जायते कामः, कामात् क्रोधोऽभिजायते, क्रोधात् भवति सम्मोहः, सम्मोहात् स्मृतिविभ्रमः, स्मृतिभ्रंशात् बुद्धिनाशो, बुद्धिनाशात् प्रणश्यति। अन्यच्च तस्य उपायः एव वर्तते। रागद्वेषवियुक्तैस्तु विषयानिन्द्रियैश्चरन् आत्मवश्यैर्विधेयात्मा प्रसादमधिगच्छति। प्रसादे सर्वदुःखानां हानिरस्योपजायते, प्रसन्नचेतसो ह्याशु बुद्धिः पर्यवतिष्ठते। गीतायाः मनोवैज्ञानिकलाभाः सन्ति यथा विषादशमनं। गीतायाः प्रभावः अस्माकं सम्पूर्णमपि जीवनं परिवर्तयितुं सामर्थ्यं स्थापयति। एषा सकारात्मकचिन्तनाय प्रेरयति। कर्मपरिणामविषये चिन्तनं परित्यज्य वर्तमानक्षणे ध्यानकेन्द्रितुं वदति। अद्यत्वे वयं पश्यामः यत् छात्राः स्वपरीक्षा परिणामे अल्पान् अंकान् प्राप्य शोकमनुभवन्ति, ततश्च आत्महत्यान् सदृशान् अनेकान् पापान् कुर्वन्ति। अतः श्रीकृष्णेन उच्यते
कर्मण्येवाधिकारस्ते मा फलेषु कदाचन मा कर्मफलहेतुर्भूर्मा ते संगोऽस्त्व कर्मणि। यत् श्रीकृष्णः वदति यत् तवाधिकारः कर्मणि एव न तु कर्मफलचिन्तने, यतो हि कर्मानुसारमेव फलप्राप्तिः सम्भवति। अतः जनैः कर्माणाम् आचरणं कर्तव्यं, न तु फलासक्तिः कर्तव्या। द्वितीयः अस्ति आत्मजागरूकता। गीता आत्मचिन्तनाय आत्मसाक्षात्काराय च प्रेरयति, येन मानवविचाराणां भावनानां च गहनबोधं विकसेत्। अयं चाभ्यासः मनोवैज्ञानिकदृष्टिकोणेन सम्बद्धः, यः मानवस्य विवेकम् अभिवर्धयति। गीतायां श्रीकृष्णः वदति यत् उद्धरेदात्मनात्मानं नात्मानम् अवसादयेत्, आत्मैव ह्यात्मनो बन्धुर् आत्मैव रिपुरात्मनः। आत्मना एव आत्मनः उद्धारः कर्तव्यः, आत्मा एव आत्मनः बन्धुः, आत्मैव आत्मनः शत्रुः च अस्ति। अतः आत्मानं न कदाचित् अवसादयेत्। तृतीयमस्ति विचारप्रबन्धनं। गीता अस्मान् नैराश्यकालेन सङ्कल्पितो भूत्वा एकं सम्यक् जीवनचर्यायै प्रेरयति। समस्याः तु अस्माकं जीवनस्य भागाः, एवं परं दृढसङ्कल्पितो भूत्वा कथं तेषां निराकरणं कर्तव्यं गीता एव अस्मान् प्रबोधयति। परिस्थितिः मनसः स्थितावाधारितः, अतः यदि मनःस्थितिः सम्यक् वर्तते तर्हि परिस्थितिः तु सम्यक् एव भविष्यति। अद्यत्वे विषादः जनानाम् एका प्रमुखा समस्या वर्तते। जनाः विषादकारणात् स्वास्थ्यविकारान् लभन्ते। अस्य मूलकारणं विचाराणाम् अप्रबन्धता वर्तते। मनः एव खलु सर्वेन्द्रियेषु सर्वप्रबलेन्द्रियः वर्तते। मनः एव सर्वविचाराणां मूलं वर्तते, परं जनानां मनः एव अनवरतं दुर्विचारैः आपूरितो भवति। अतः एव उच्यते मनः एव मनुष्याणां कारणं बन्धमोक्षयोः। चतुर्थमस्ति व्यवस्थितदिनचर्या। समाजे जनाः बाह्योन्नत्यै एव प्रयासरताः वर्तन्ते, परं ते मानसिकोन्नत्याभावात् निरन्तरं स्वास्थ्यसमस्यानां भोगिनः भवन्ति। तथा च तेषां समस्यानां समाधानम् अन्वेष्टारः सम्पूर्णजीवनमपि नाशयन्ति। सर्वमेतत् अव्यवस्थितदिनचर्यायाः एव परिणामः। परं गीतायाम् एतेषां निवारणं सुस्पष्टतया वर्णितं वर्तते। गीतायाम् आहारव्यवहारसदृशाः नैके विषयाः वर्णिताः सन्ति, ये सुव्यवस्थितदिनचर्यायै आवश्यकाः। ततश्च येन मानवस्य बाह्योन्नत्या सह मानसिकोन्नतिः अपि भवति चेत् इत्यनेन अस्माकम् उपसंहारः निष्कर्षः अस्ति यत् गीता अस्माकं जीवनपरिवर्तनी रचना अस्ति। गीतया एव अस्माकं व्यक्तित्वविकासोऽपि भवति। जनानां सामान्यवधारणा वर्तते यत् सज्जनाः एव भगवतः भक्ताः भवन्ति, परं गीतायां श्रीकृष्णेन उच्यते यत् अपि चेत् दुराचारो भजते माम् अनन्यभाक् साधुरेव समन्तव्यः सम्यग् व्यवसितो हि सः। अर्थात् यदि कोऽपि दुराचारी अपि अनन्यभावेन भगवतं भजते, सोऽपि साधुरेव मन्तव्यः। अन्यच्च अन्ते उक्तं सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज, अहं त्वा सर्वपापेभ्यो मोक्षयिष्यामि मा शुचः। अन्ततः श्रीकृष्णः स्वभक्तान् कथयति यत् सर्वधर्मान् परित्यज्य मम शरणं गृह्णातु, अहं त्वां सर्वपापेभ्यो मुक्तो करिष्यामि। जनानां वैयक्तिकं पुनरुत्थानं निश्चयमेव विकसितसमाजसंरचनायाः मार्गः वर्तते। अतः सर्वैः स्वमनसः योग्यतावर्धनार्थं गीता अध्येतव्या। ओम्। ध्यायतो विषयान् पुंसः अस्मिन् श्लोके बुद्धिनाशात् प्रणश्यति इत्युक्तम् अन्ते। बुद्धिनाशो नाम बुद्धिनाशः यदा वयम् एषः क्रमः अस्ति यथा ध्यायतो विषयान् पुंसः पुनः सङ्गस्तेषुपजायते, सङ्गात् सञ्जायते कामः, कामात् क्रोधोऽभिजायते, अन्यच्च क्रोधात् भवति सम्मोहः, सम्मोहात् स्मृतिविभ्रमः, स्मृतिभ्रंशात् यदा अस्माकम् एतत् कालक्रमं बुद्धिनाश शब्दस्य अर्थः बुद्धिनाश अर्थात् विवेकशक्तिः यदा क्षीणा भवति। विवेकशक्ति इत्युक्ते सम्यक् अन्यच्च असम्यक् मध्ये यदा वयं भेदं कर्तुं न पारयामः, एषा एव विवेकशक्तिः वर्तते। अन्यच्च यदा एषा एव नष्टा भवति, एतदेव अत्र उदाहरितम्। एवं वक्तव्यं युक्तायुक्त विवेक बुद्धेः नाशः, युक्तायुक्त विवेकस्य नाशः बुद्धिनाशः। सामान्य बुद्धिस्तु भवति तदानीमपि, किन्तु किं युक्तं किम् अयुक्तम् इति निश्चेतुं न समर्थो भवति इत्यर्थः। अस्तु आचार्य अन्यत् पृच्छन्तु। शोभनं प्रतिपादितं बहु समीचीनमस्ति। अस्तु एवम्।